अत प्रथमं दशकं श्रीभगवन्महिमानुवर्णनं सान्द्रानन्तावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे वसन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये लप्ते तन्यते तन्वा वाचा धिया वा भजति बत जनः शुद्धदैव स्फुटेयम् एते तावत् वयन्तु स्थिरतरमनसा विश्वपीडावगत्यै निःशेषात्मानमेनं गुरुपवनपुराधीश मेवाश्रयामः तत्त्वय्यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते अपुरिति बहुशत् श्रूयते व्यासवाक्यम् तत्त्वच्चत्वाद्यतच्छादित परचुकच्चिद्गर्भदि निर्भास्वरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि शुभकदमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं तत्त्वमाहुस्ततात्मा तस्मान्नो निष्कलत्वं सकल इति वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजपजसे यत्क्रियामीक्षणाख्याम् तेनैवोतेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमति श्रोतायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभवाकुण्ठवैकुण्ठरूपं तत्ते प्रख्यत्र तारातर ललितकला यावलीखेलिकारं लावण्यस्यैकसारं सुकृतिजनतृषां पूर्णपुण्यावतारं लक्ष्मी निःशङ्कलीलानिलयनमम् अमृतस्यन्तसन्तोषमन्तः सिञ्चत्सञ्चिन्तकानाम् अपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवकेतावः जीवभाजाम् इत्येवं पूर्वमालोचितमचित मया नैव मध्याभिजाने नोच्छे जीवाः कतौ वा मधुरतरमितं तत्त्वपुश्चित्रसार्त्रं नेत्रैः श्रोत्रैस्तपीत्वा परमरसजुताम्बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमभि परस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रं वितरति परमानन्तसान्द्राङ्गतिं च इत्तन्निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रन्थं चक्रवाडी त्रिममपि चलति त्रिममपि रसति व्यर्थमतिव्रजोऽयम् कारुण्यात् काममन्यं ततति खलु परे स्वात्मतत्त्वविशेषात् ऐश्वर्यातिष्ठतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं संयुच्चैरारमन्ति प्रतिपतमथुरे केदनास्फीतभाग्याः पञ्चात्मा राम एवेत् यतुकुलगुणगणातार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारिवीर्यं विमलमपि यशो निःस्पृहैशोपगीतम् अङ्का सदा श्रीरखिल विदसिन स्वापिते सङ्गवार्था तत्त्वादाकारवासिन् मुरगर भगवत्सप्तमुख्याश्रयोऽसि नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते
अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्शिकिरीटमूर्ततिलकत्प्रोद्भासित बालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् घण्टोत्यन्मकराभकुण्डलयुगं घण्टोच्छ्वलत्कौस्तुभम् त्वत्रूपवनमाल्यहारपटलश्रीवत्स दीपं भजे दीभ्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्कस्तगतगता सङ्कतगता शङ्कारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्पिनीम् आलम्पे विमलाम्बुजत्युदिपतां मूर्तिं तवात्तिच्चितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनितानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तत्रूपमाश्यत्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् उष्णादि विष्णो विभो तत्थातृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो तत्रूपमानोज्ञः प्रेमस्थैर्यमयात चापलपला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीय हृतैवेयं परेष्वस्तिरेत् यस्मिन्नन्यतपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ताः भक्ता जनाः तेष्वेषा वसति तिथिरैव तैदः प्रस्तावतत्तातरा एवं भूतमनोज्ञता वसुता निष्यन्द सन्दोहनं तत्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सत्य प्रेरयते मतिं मतयते रोमाञ्चयत्कङ्ककं यासिञ्चत्यपि शीतपार्श्वशिबिसरैरानन्द मूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगस्त्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव पुरुषैर्लप्या रमावल्लभ निष्कामन्यतस्वधर्मचरणं यत्कर्म योगापितं तत्तूरेत्यपलैव्यतौ पनिषत ज्ञानो न फलप्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वातीयसी श्रेयसी अध्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपते तवाप्युचितता यामान्ति मायान्ति किं तावता दृष्ट्वा दर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनः सिद्धार्थम् अमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः तद्भक्तिस्तु गता रसामृतरजरी निर्मज्जनेन स्वयं नित्यन्ती विमलप्रबोधपदवीमक्लेशदस्तन्वती सत्यसिद्धिकरी जयत्ययी विभो कैवातु मे त्वत्पद प्रेम प्रौढिरसात्रतातृततरं वातालयातीश्वर नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रथमपरसिन्धौ निपतिताः
स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः स्वयि खलु रमन्ते परममून् अहन्तन्यान्मन्ये समतिगत सर्वाभिलषितान् तदक्लिष्टं कष्टं तव सेवारसपरेभिः जनासक्तं चित्तं भवति पथ विष्णो कुरुदयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्कायं कायं कुहचन विवस्यामि विजने कृपा ते जाता चेत् किमिव न हि लप्यन्तनुप्रताम् मतीयक्लेशौ कः प्रशम न दशा नाम कियती न के लोकेऽस्मिन् न निशमयि लोकापिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विततते मुनिप्रौढारूढा जगति खलु कूटात्मकतयः भवत्पादाम्भोजस्मरणविर्जो नारदमुखाः क्षरन्ति शस्वैरं सततपरिनिर्बाधपरचिच्चतानन्दा त्वयितः प्रसर परिमग्नाखिमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौ खन्न खलु कृति सन्देहकणिका न चेत् व्यासस्योक्तिस्तव च वचनं तव च वचनं नैकमवच न चेत् व्यासस्योक्तिस्तव च वचनं नैकमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमथुरात्मकत् गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिपोदोतयमिलन् महानन्दा त्वयि तन्तिषति किमतः प्रात्यमपरम् इतूय क्लेशान् मे कुरु चरणयुग्मन्धृतरसम् भवत्क्षेत्र प्राप्तौ कर्मभि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्षाणे घ्राणं श्रवणमपि ते चारुचरिते प्रबुधा दिव्यादिप्रसभचलिते प्रबुधादिव्यादिप्रसभचलिते मामककृती त्वतीयं तत्रूपं परमसुखचित्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुर्पशमपीडा परिभवान् मरुत्के हातीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये चकिमितम् अकीर्तिस्ते मा भूत्वरत कथ भारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुर्माङ्कंसतमन किमुक्तैर्भूयोभिस्तव हि करुणा यावतु यात् अहं तावत्तेव विविधार्थप्रलपितः पुरक्लृप्ते पाते वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तन् नतिनुति निषेवा विरचयन् नारायणाखिल कुरो भगवन्नमस्ते नारायणाखिल कुरो भगवन्नमस्ते। धन्यवाद भगिनी।